तस्मै श्री गुरुवे नमः। नमो नमः। सर्वप्रथमं मदीये परिचयं प्रस्तुत करोमि। मम नाम डॉक्टर सुभाष चंद्र मीणा अस्ति। अहं सम्प्रति केंद्रीय संस्कृत विश्वविद्यालय जयपुर परिसरे व्याकरण विद्याशाखायाम् अध्यापनं कार्यं करोमि। अहं संस्कृत विषये विशेष रुचि धारयामि। मम शैक्षणिक यात्रा 10वीं कक्षातः शास्त्री कक्षापर्यन्तं मम ग्रामे शास्त्री महाविद्यालय वर्तते, तत्रैव अभवत्। अनन्तरम् आचार्यपदवीं राजस्थान संस्कृत विश्वविद्यालयतः प्राप्तवान्। अनन्तरं शोधे मम रुचि अस्ति, तस्मात् कारणात् अहं केंद्रीय संस्कृत विश्वविद्यालये जयपुर परिसरतः 2018 तमे वर्षे विद्यावारिधि इति उपाधि प्राप्तवान्। अहं 6 विषयेषु स्नातकोत्तर उपाधि लब्धवान्। हिस्ट्री, हिंदी, रूरल डेवलपमेंट, सोशल वर्क, समाजशास्त्र, संस्कृत आदयः। सम्प्रति अहं जोधपुरतः विद्यावाचस्पति उपाधि कृते मम अध्ययनं प्रचलति। अद्य वयं समास विषये सामान्य परिचर्चा कुर्मः। समास विषये समासस्य उत्पत्ति कथं, समास शब्दस्य उत्पत्ति कथम् अभवत्, अस्मिन् विषये चर्चा कुर्मः। समास शम उपसर्गपूर्वकम् अस धातु घय प्रत्यय भूत्वा समास इति पदं निष्पन्नं जातम्। अतः यदि समास विषयं चिन्तनं कुर्मः तर्हि शम सनं समासः, संक्षिप्तीकरण समासः, द्वयो वा अधिकानां पदानाम् एकपदी भावः समासः। एकपदी अनेक पदानाम् एकपदी भवनमपि समासः कथ्यते। समास विषये अनेके आचार्य भिन्नं भिन्नं मतं प्रस्तुतवन्तः। पाणिनीय परंपरानुसारेण समर्थ पदविधिः। अत्र राज्ञ पुरुष इति राजपुरुषः, अत्र राज्ञ तथा च पुरुषः उभयोः पदयोः परस्परं सम्बन्धं वर्तते। यथा राजन्नश् पुरुषु अत्र विभक्तिलोक भूत्वा राजपुरुष इति पदं निष्पन्नम्। काशिकावृत्ते की अनेक पदानां परस्परं सम्बन्धं भवति, तेषां पदानां समर्थता आवश्यकं भवेत्। परिभाषया यः कश्चित् शास्त्रे पदविधि श्रूयते सः सर्व समर्थो वेदितव्यः। विधीयते इति विधि, पदानां विधि इति पदविधि, स पुनः समासादि समर्थ शक्तः। विग्रहवाक्यार्थानाम् अभिधाने ये शक्तय स समर्थो वेदितव्यम्। अर्थात अथवा समर्थ पदाश्रितत्वात् समर्थः समर्थानां पदानां संबंधार्थानां संश्लिष्टार्थानां विधीयेतव्यम्। सिद्धांत कौमुदी अनुसारेण पद संबंधी यो विधि स समर्थाश्रितो बोध्या। प्राकडार समासः शैशुपः प्रौढमनारामायणमपि कथ्यते। समर्थ पदस्य विषये उक्तं च समर्थाश्रितो इति। अर्थात सूत्रे समर्थ शब्दानां लाक्षणिक इति भावः। अर्थात यदि वयं पश्यामः सूत्रे समर्थ शब्द समाश्रितो अर्थं लाक्षणिकं वर्तते, स्वयं समासः समर्थ न अस्ति, अपितु समर्थ पदानाम् आश्रये भूत्वा पदविधि यथा अभिप्रेरिते भवति तथैव भवति। शब्दरत्नानुसारेण यदि वयं चर्चा कुर्मः तर्हि अस्मिन् परम्परायां सामर्थ्यम् अस्ति। समासे सामर्थ्यं पदानां परस्परम् अर्थसम्बन्धस्य रूपे ग्रहणं करोति। समासे द्विविधौ सामर्थ्यं भवति। अर्थात समासे सामर्थ्यता भवति। विपेक्षालक्षणं सामर्थ्यम्, एकार्थीभावलक्षणं सामर्थ्यम्। तत्वबोधने अनुसार सामर्थ्यं च द्विधम्, विपेक्षालक्षणं च एकार्थीभावलक्षणं च। एकार्थीभावपन्न पद समुदाय विशेषत्वं समासत्वं, यथा गंगाया जलम गंगाजलम।
विभक्ति लुप्यते तत्र तदर्थस्तु प्रतीयते पदानां चैव पदं ते समासे सो अभिधीयते। वृत्ति विषये यत्र चर्चा कुर्मः। प्रार्थाभिधानं वृत्तिः, कृदन्तवृत्तिः, तद्धितवृत्तिः, समासवृत्तिः, एकशेषवृत्तिः, सनातनधात्ववृत्तिः। एतत् प्रकारेण पञ्चवृत्तयः। विग्रह, विग्रह किं भवति? वृत्ति अर्थबोधकं वाक्यं विग्रहम्। यथा कृत तद्धित समास आदि वृत्ति भवति न, तथैव यथा राज्ञपुरुषे राजपुरुषे अत्र विग्रह भवति। राजपुरुषस्य विग्रह राज्ञपुरुषे भी राजपुरुषे। च लौकिक अलौकिकम द्विधा। लौकिक विग्रह अर्थात लौकिके प्रयुक्ते जाते हैं, यथा राज्ञपुरुषे। अलौकिक विग्रह केवलं व्याकरण प्रक्रिया करणार्थम अलौकिक विग्रह स्वीकरोति, यथा राजन्नस्पृशु स्वपद विग्रह इति अलौकिक विग्रह भवति। अश्वपद विग्रह यथा राज्ञपुरुषः। समास षड्भेदः, यथा शुभां शुभा तिंगा नामना धातुना अथ तिंगा तिंगा शुभन्तेन इति च गेयं समास षड्विधो बुद्धै इति। शुभां शुभा अर्थात शुभन्तेन सह शुभन्तस्य समास भवति स यथा राजपुरुषः। शुभां तिंगा अर्थात शुभन्तेन सह तिङन्तस्य समास भवति यथा पर्यभूषत्। शुभां नामना शुभन्तेन सह नामना समास भवति यथा कुंभकार, कुंभं करोति इति कुंभकारः। शुभां शुभन्तेन सह धातुना समास भवति यथा कटप्रू। तिङन्तेन सह तिङन्तस्य समास भवति यथा पीबत खादतः। तिङन्तेन सह शुभन्तेन शुभन्तस्य समास भवति यथा जैस्तवः। एतत् प्रकारेण पाणिनीय व्याकरणे मुख्यतः चत्वारः समासः प्रसिद्धाः। अव्ययभाव, तत्पुरुष, बहुब्रीहि, द्वन्द्वः। अव्ययभाव समास अर्थात अव्ययम संपद्यते इति अव्ययभावः। प्रायेण पूर्व पदार्थ प्रधानो अव्ययभाव समास कथ्यते। अर्थात यत्र पूर्वपदम अव्ययम भवति पूर्वपदस्य प्रधानता भवति स अव्ययभाव समास इति कथ्यते। यथा कृष्णस्य समीपम उपकृष्णम, गंगाया समीपम उपगंगम, दिने दिने प्रतिदिनम, यथाशक्ति शक्तिम अनतिक्रम्य। तत्पुरुष समासः प्रायेण उत्तर पदार्थ प्रधानो भवति तत्पुरुष समास कथ्यते। अर्थात यत्र उत्तर पदम प्रधानं भवति तथा च पूर्वपदस्य उत्तरपदेन से समास संबंध सह विभक्ति संबंध भवति स तत्पुरुष समासः। यथा राज्ञपुरुषः। तत्पुरुषेऽपि अनेके भेदाः, यथा सामान्य तत्पुरुष। सामान्य तत्पुरुष अत्र अस्मिन् समासे विभक्त्यर्थ कृते प्रयोगं करोति। यथा द्वितीया विभक्ति कृते द्वितीया तत्पुरुष समासः। अत्र द्वितीया विभक्ति प्रयोगं कुर्वन्ति। कृष्णं सीते कृष्णश्रीतः। तृतीया तत्पुरुष कृते तृतीया विभक्ति प्रयोगं करोति। शङ्कुल्याखण्डे शङ्कुलाखण्डे। चतुर्थी तत्पुरुष समासः यूपायदारो यूपदारो। पंचमी तत्पुरुष समासः चोरादभयं चोरभयं। षष्ठी तत्पुरुष समासः राज्ञपुरुषः राजपुरुषः। अत्र षष्ठी विभक्ति प्रयोगं कुर्वन्ति। सप्तमी तत्पुरुष समासः अक्षेषुषोण्डः अक्षशोण्डः। अथ च नय तत्पुरुष समासः निषेधार्थक न शब्दस्य अन्य शब्देन से समास भवति इति नय तत्पुरुष समास कथ्यते। यथा न ब्राह्मण इति अब्राह्मण। कर्मधारय समासः। कर्मधारय समासः समानाधिकरण समास अपि कथ्यते। यत्र पूर्वपदे विशेषणं तथा च उत्तरपदे विशेष्य भवति सः कर्मधारय समास कथ्यते। यथा कृष्णसर्पः कृष्णसर्पः। अत्र कृष्णः विशेषणं वर्तते, सर्पः विशेष्य वर्तते। अतः अत्र सामान्यतः विशेषण विशेष्य संबंध भाव भवति। द्विगु समासः। यत्र पूर्वपदं संख्यावाचक भवति स द्विगु समासः। यथा पंचानां राज्ञानां समासः पंचराजम्। अत्र पंच संख्या वर्तते। त्रयाणां लोकानां समारः। अत्र त्रिलोकी। पूर्वपदं संख्यावाचक वर्तते। अत्र पश्यतु भवान् त्रिलोकी त्रयाणां लोकानां समारः। प्रादि तत्पुरुष समासे यत्र पूर्वपदम् उपसर्गयुक्तं
भवेयुः शय प्रादि तत्पुरुषसमासः यथा प्रगते आचार्य प्राचार्य। अत्र पूर्वपदम् उपसर्ग अस्ति, प्र उपसर्ग वर्तते। गति तत्पुरुषसमासः यत्र गतिसंज्ञक शब्देन सह समासः भवति स यथा अनुगंगम गंगायाम अनुगतः अनुगंगम। उपपद तत्पुरुषसमासः यत्र उपपद विभक्ति भवति सैव उपपद समासः यथा कुंभम करोति इति कुंभकारः। बहुव्रीहि समासः प्रायेण अन्ये पदार्थ प्रधानो भवति स बहुव्रीहि इति कथ्यते। यत्र समस्त पदस्य अर्थ न पूर्वपदम न च उत्तरपदम अपितु अन्य पदार्थ बोधयति स बहुव्रीहि समास इति कथ्यते। यथा पीताम्बरम अम्बरम यस्य च पीताम्बरम, चंद्र इव मुखम यस्य च चंद्रमुखम, नीलम कंठम यस्य च नीलकंठ भगवत शिव कृते। एवं प्रकार में पश्यामि कि अन्य अर्थ ये प्रधानता भवति तत्र द्वंद्व समास है। प्रायेण उभयो पदार्थ प्रधानो भवति स द्वंद्व समास इति कथ्यते। यत्र समासे सर्वाणि पदानि प्रधानानि भवन्ति तथा च इतरेतर संबंध भवति स द्वंद्व समास इति कथ्यते। यथा रामश्च कृष्णस्य रामकृष्णौ, माता च पिता च माता पितरौ। द्वंद्व मुख्यतः त्रय भेदा। इतरेत्व द्वंद्व है रामश्च कृष्णस्य रामकृष्ण। एक शेष द्वंद्व है माता च पिता च पितरौ। समाहार द्वंद्व है पाणी च पाणिपादम। एतत् प्रकारेण वयं पश्यामः यत् समासस्य सामान्य परिचयं वयम् अत्र पठिष्यामः। भवन्तः सर्वे जानन्ति स्म यत् संस्कृत भाषा भारतीय ज्ञान परंपरायां महत्वपूर्ण भाषा अस्ति। अतः संस्कृत अध्ययन अध्यापने माध्यमेन भारतीय ज्ञान परंपराया संरक्षणे योगदानं दातुम् अहं सदैव प्रयत्नशीलोऽस्मि। संस्कृतं न केवलं भाषा अपितु एकं जीवनं शैली अपि वर्तते। अस्माकं भारत सर्वकार माध्यमेन अस्माकं 2000 शिक्षा नीतौ मध्ये अपि भाषायाः संरक्षणां प्रति अस्माकं भारत सर्वकार प्रयासं करोति। अन्यच्च अस्माकं भारतस्य सर्वकारस्य ध्येयं वर्तते विकसित भारत 2047। विकसित तर्हि अस्माकम् इति परिश्रम करिष्यन्ति कथमेव अस्माकं संस्कारितवान् शिक्षा भवेयुः। अस्माकं मध्ये संस्कार शिक्षा यदि भविष्यति निश्चितरूपेण वयं सर्वे मिलित्वा यदि प्रयासं करिष्यन्ति शिक्षित भारतं निश्चितरूपेण वयम् अस्माकं भारतसर्वकारस्य ध्येयवाक्यं पूर्णं प्राप्स्यन्ति। केवलं संस्कृतम् अध्ययनस्य केन्द्रं नास्ति अपितु इतः संस्कारः अपि उत्पन्नः जायते। संस्कारेण माध्यमेन वयम् अस्माकं समाजस्य इतरसमासे अपि वयं पश्यन्ति अनेकाः तत्र कुरीत्याः प्रचलति। कथम एव समाजे परिवर्तनं, कथम एव समाजे सकारात्मक परिवर्तनं भवनीयम्, एतत् कृते वयं सर्वे प्रयासं करिष्यन्ति। निश्चितरूपेण वयं न केवलं शिक्षका अपितु इतर कार्यपि सामाजिक कार्यपि अस्माकं दायित्वं वर्तते। यदि वयं किमपि उत्तरदायित्वं प्राप्स्यन्ति पूर्वं वयं सर्वे मिलित्वा करिष्यामः। एतत् अस्माकं ध्येयः भवनीयम्। अन्येपि इदानीं वयं पश्यामः यदि संस्कृतस्य संरक्षणं भविष्यति अस्माकं भारतीय परंपरायाः या स्थिति पूर्वमेव आसीत् तादृशी स्थिति पुनरेकवारम् आगमिष्यति इति अस्माकं ध्येयं भवनीयम्। अस्माकं वयं संस्कृतस्य प्रचार प्रसारार्थं ये केऽपि प्रयासः सकारात्मक प्रयासः करणीयम् इति अस्माकं ध्येयः भवनीयम्। एतत् उक्त्वा अहं विरमामि। धन्यवादः।